वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्त्यसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्ग पद्मनाभप्रिया पारिषद्या परशतं विघ्नं निघ्नं दिशततं विश्वक्सेनं तमाश्रयेत्। गोविन्द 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 अस्य श्रीभगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे कृष्णाकावेर्योर्मध्यदेशे आदिवराहक्षेत्रे सुवर्णमुखरी उत्तरदिग्भागे पद्मसरोवरी तीर्थसमीपे शुकपुरी अग्रहारे वर्तमाने व्यावहारिक चान्द्रमानेन प्रभवादि षष्ठिस्त्रीविजयाभ्युदय नाम संवत्सराणामध्ये मंगलकरक्रोधि नाम संवत्सरे दक्षिणायने वर्षऋतु श्रावणमासे शुक्लपक्षे सप्तम्यां शुभऋतौ वासरः भानुवासरयुक्तायां स्वातिनक्षत्रयुक्तायां शुभयोग वरजिकरण एवं गुणविशेषण विशिष्टायामस्यां शुभऋतौ श्रीभगवदाज्ञा भगवत्प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रियपदे पुरुषोत्तमस्य अगणितानेक कल्याण गुणगणैकदानस्य अपारकारुण्य सौशील्य सौहार्द सौन्दर्य वात्सल्य ऐश्वर्य महोददे जगद्रक्षणार्थम् अवतीर्णस्य श्री श्रीनिवास स्वामिनः प्रीत्यर्थम् श्रीनिवासस्य दिव्यमहिष्याः जगत्कारणभूतायाः श्री पद्मावतीनायिक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं विशेषतः యజమానస్య గోత్రోద్భవస్యాం. అందరూ మీ యొక్క గోత్రము, మీ పెద్దల పేరు, మీ పేరు, మీ భార్య పిల్లల పేర్లన్నీ కూడా ఒకసారి సంకల్పం చేసుకోండి, స్మరించుకోండి. எல்லாரும் உங்கள் பேரு, கோத்திரம், நட்சத்திரம், உங்கள் பெரியவா பேர், உங்கள் பேர், உங்கள் பசங்க பேர் எல்லாமே ஒரு வாட்டி ஸ்மரணம் பண்ணிக்கோங்க. आपका गोत्र और नाम स्मरण कीजिए, संकल्प कीजिए, नमस्कार कीजिए. चपंडी मम क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं धन कनक वस्तु वाहन अभिवृद्ध्यर्थं राजद्वारे सर्वकार्यानुकूल सिद्ध्यर्थं विशेषतः దేనికోసమైతే మీరు ఈ కళ్యాణోత్సవాన్ని సంకల్పించి అమ్మవారికి చేస్తున్నారో ఆ యొక్క కోరికను ఒక్కసారి అమ్మవారికి విజ్ఞాపనం చేసుకోండి. எதனால நீங்கள் இந்த கல்யாணோற்சவத்தை பண்ணுறீங்களோ அதை संकल्पத்தை ஒரு வாட்டி தாயாருக்கு விज्ञापனம் பண்ணுங்க. जिस कामना के लिए आप ये उत्सव कर रही है उस कामना को एक बार माता जी को विज्ञापन कीजिए. చెప్పండి मम मनोभीष्ट फल सिद्ध्यर्थं श्री अलर्मेल मंगा समेत श्रीनिवास स्वामिनः नित्य कल्याण महोत्सवं आचार्य अनेन सहायेन कारयिष्ये. అందరూ నమస్కారం చేయండి. అలమేలు మంగ వరద గో
గంట సేపు అమ్మవారి యొక్క ఈ కైంకర్యం ఉంటుంది. 11 గంటల వరకు లౌకికమైన విషయాలను పక్కన పెట్టి భగవంతుడిపైన ధ్యానంతో గడిపి అమ్మవారి అనుగ్రహానికి పాత్రులు కావాలని కోరుకుంటున్నాను. सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम्. नमः पद्मावत्यै. पद्मावती अम्मनवर कल्याणोत्सव ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರ ಶುಕಪುರಿ ಅಗ್ರಹಾರ ಎಂಬುದಾಗಿ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಂತಹ ಕ್ಷೇತ್ರ. ಕಲ್ಯಾಣಪುರ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಈ ಕ್ಷೇತ್ರಕ್ಕೆ ಹೆಸರಿದೆ. ಕಲ್ಯಾಣಪುರವಾಸಿನಿ ಎಂಬುದಾಗಿ ತಾಯಿಯನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾರೆ, ಆರಾಧಿಸುತ್ತಾರೆ, ಅರ್ಚಿಸುತ್ತಾರೆ. ಕಾರುಣ್ಯ ಕಲ್ಪಲತಿಗಳಾದಂತಹ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಲೋಕ ಕಲ್ಯಾಣಾರ್ಥವಾಗಿ ಶ್ರೀನಿವಾಸ ದೇವರು ಹೇಗೆ ತಿರುಮಲ ಕ್ಷೇತ್ರದಲ್ಲಿ ಪ್ರತಿನಿತ್ಯ ಕಲ್ಯಾಣೋತ್ಸವಾದಿಗಳನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತಾರೆ ಭಕ್ತರಿಂದ, ಅದೇ ರೀತಿಯಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಕೂಡ ಭಕ್ತರಿಂದ ಲೋಕಾನುಗ್ರಹ ಕಾಂಕ್ಷಿಣಿಯಾಗಿರ್ತಕ್ಕಂತಹ ತಾಯಿ ಅನೇಕ ಉತ್ಸವಗಳನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತಾರೆ. ಅದರಲ್ಲಿ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅನ್ನುವಂತಹದ್ದು ಬಹಳ ಶ್ರೇಷ್ಠವಾಗಿರುವಂತಹದ್ದು. ಇಂತಹ ಉತ್ಸವದಲ್ಲಿ ದೇಶದ ನಾನಾ ಮೂಲೆಗಳಿಂದ ಬಂದ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದಾರೆ. ಬಂದ ಆ ಭಕ್ತರಿಂದ ಅರ್ಚಕ ವರೇಣ್ಯರು ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿದ್ದಾರೆ. ಪ್ರತಿಯೊಬ್ಬರೂ ಕೂಡ ಬಹಳ ಶ್ರದ್ಧೆಯಿಂದ ಸಂಕಲ್ಪದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು, ಇನ್ನು ಯಾರು ಈ ಕ್ಷೇತ್ರಕ್ಕೆ ಸನ್ನಿಧಾನಕ್ಕೆ ಬಂದಿಲ್ಲವೋ, ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೇ ನೋಡ್ತಾ ಇದ್ದಾರೋ, ಅವರೂ ಕೂಡ ತಮ್ಮ ಮನೆಯಲ್ಲಿಯೇ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿ ತಾಯಿಯ ಈ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇರುವಂತಹದ್ದು. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದಿಂದ ಆರಂಭವಾಗ್ತಾ ಇದೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸ್ತಾ ಇದ್ದಾರೆ. ಸಕಲ ವಿಘ್ನಗಳನ್ನು ದೂರ ಮಾಡತಕ್ಕಂತಹ ವಿಶೇಷವಾದಂತಹ ಅನುಗ್ರಹ ವಿಶ್ವಕ್ಸೇನ ದೇವರು ಎಲ್ಲರ ಮೇಲೆ ಮಾಡಲಿದ್ದಾರೆ. ಅದಕ್ಕಾಗಿಯೇ ಅವರ ಪೂಜೆ, ಅಂತಹ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿದ ನಂತರ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮ ಅದನ್ನು ಪೂರ್ಣಗೊಳಿಸುತ್ತಾರೆ. ತದನಂತರ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ತಾಯಿಯ ಎಡಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ, ಶ್ರೀನಿವಾಸ ದೇವರ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ತಕ್ಕಂತಹದ್ದು, ಯಜ್ಞೋಪವೀತವನ್ನು ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಸಮರ್ಪಣೆ ಮಾಡ್ತಕ್ಕಂತಹದ್ದು. ಯಜ್ಞೋಪವೀತ ಸಮರ್ಪಣೆಯ ನಂತರ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನಡೆಸಿಕೊಡುತ್ತಾರೆ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಿಸಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿಯನ್ನು ಇರಿಸಿ ಪುಷ್ಪಮಾಲೆ ಅದರ ಮೇಲೆ ಇರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ನಂತರ ಆ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೂ ಕೂಡ ಅರ್ಪಿಸಿ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನಕ್ಕೆ ಅರ್ಪಿಸುತ್ತಾರೆ. ತದನಂತರ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯ, ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯ ನಂತರ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕುರಳಿಗೆ ಆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ, ಕರ್ಪೂರ ನೀರಾಜನ, ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣ, ಹೀಗೆ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ಅತ್ಯಂತ ವೈಭವದಿಂದ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ ಅರ್ಚಕ ವರೇಣ್ಯರು. ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾದಂತಹ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ತಮ್ಮ ಈ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಸಂದರ್ಭದಲ್ಲಿ ವೇದ ಪಂಡಿತರಿಂದ ವೇದ ಪಾರಾಯಣ ರೂಪವಾದ ಸೇವೆಯನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತಾರೆ. ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನು ವೇದ ಪಂಡಿತರು ವೇದ ಪಾರಾಯಣದೊಂದಿಗೆ ಸ್ತುತಿಸ್ತಾ ಇದ್ದರೆ, ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಆ ವೇದ ಪಾರಾಯಣವನ್ನು ಕೇಳುತ್ತಾ ಶ್ರವಣ ರೂಪವಾದ ಭಕ್ತಿಯನ್ನು ಮಾಡೋಣ ಆ ಭಗವಂತನಲ್ಲಿ ಹಾಗೂ ಭಗವತಿಯಾದಂತಹ ಪದ್ಮಾವತಿಯಲ್ಲಿ. ಅಂತಹ ಆ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಲೋಕ ಕಲ್ಯಾಣಾರ್ಥವಾಗಿ ನಡೆಸ್ತಾ ಇರತಕ್ಕಂತಹ ಕಾರ್ಯಕ್ರಮ ವೇದ ಪಾರಾಯಣವನ್ನು ಕೇಳುವ ಭಾಗ್ಯವನ್ನು ನಮ್ಮೆಲ್ಲರಿಗೆ ಕಲ್ಪಿಸಿಕೊಡ್ತಾ ಇದೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಪಾರಾಯಣ ರೂಪವಾದ ಸೇವೆಯನ್ನು ಸಮರ್ಪಿಸುತ್ತಾರೆ. ಆ ವೇದ ಪಾರಾಯಣವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಕೇಳೋಣ, ಕೇಳಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ, ಪದ್ಮಪ್ರಿಯೆ ಪದ್ಮಿನಿ ಪದ್ಮಹಸ್ತೆ, ಪದ್ಮಾಲಯೇ ಪದ್ಮದಳಾಯತಾಕ್ಷಿ, ವಿಶ್ವಪ್ರಿಯೆ ವಿಷ್ಣು ಮನೋನುಕೂಲೆ, ತ್ವತ್ಪಾದ ಪದ್ಮಮಯಿ ಸನ್ನಿಧತ್ವ. ನಿನ್ನ ಪಾದ ಕಮಲಗಳನ್ನು ನನ್ನ ಹೃದಯದಲ್ಲಿ ಇರಿಸಿ ನನ್ನನ್ನು ಉದ್ಧರಿಸು ಹೇ ತಾಯಿ ಎಂಬುದಾಗಿ ಆ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಪ್ರಾರ್ಥಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಪದ್ಮಾವತ್ಯೈ ನಮಃ. ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ, ಪದ್ಮಾವತಿ ರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ. ಕೌಶೇಯಪೀತವಸನಾಂ ಅರವಿಂದನೇತ್ರಾಂ, ಪದ್ಮದ್ವಯಾಭಯವರೋದ್ಯತ ಪದ್ಮಹಸ್ತಾಂ,
उद्यर्च्य तार्कसदृशीं परमाङ्कसंस्थां ध्यायेत् विधीशनुतपादयुगां जनित्रीं ध्यायेत् ವಿಧೀಶನುತಪಾದಯುಗಾಂ ಜನಿತ್ರೀಂ. ಬ್ರಹ್ಮಾದಿ ದೇವತೆಗಳಿಂದ ಸರ್ವದಾ ನಮಸ್ಕರಿಸಲ್ಪಡ್ತಕ್ಕಂತಹ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಶರಣು ಹೊಂದೋಣ. ಲೋಕದ ಸೃಷ್ಟಿ ಸ್ಥಿತಿ ಲಯ ನಿಯಮನ ಜ್ಞಾನ ಅಜ್ಞಾನ ಬಂಧ ಮೋಕ್ಷ ಇವುಗಳಿಗೆಲ್ಲ ಕಾರಣೀಭೂತಳಾಗಿರ್ತಕ್ಕಂಥವಳು. ಎಲ್ಲರಲ್ಲಿಯೂ ಕೂಡ ವಿಶೇಷವಾದಂತಹ ಸ್ವಾಮಿಯ ಜ್ಞಾನವನ್ನು ಪಡೆದುಕೊಳ್ಳಲಿಕ್ಕೆ ಉತ್ಸಾಹವನ್ನು ವರ್ಧಿಸ್ತಕ್ಕಂಥವಳು. ಅಂತಹ ಆ ತಾಯಿ ನಮ್ಮೆಲ್ಲರನ್ನು ಕೂಡ ತನ್ನ ಕರುಣಾರೂಪವಾದಂತಹ ಪವಿತ್ರೇಣ ಪುನಾಹಿಮಾ ಶುಕ್ರೇಣ ದೇವದೀಜ್ಯತೆ ಕೃತ್ವಾ ಕೃತೋ ಕುಮ್ರಜೋ ಯದ್ದೇ ಪವಿತ್ರಮರ್ಜಸಿ ವಿಡದಮಂತರ ಮದೇನ ಪುನೀಮಹೇ ಭಾಭ್ಯಾಂ ದೇವ ಸವಿತಃ ಪವಿತ್ರೇಣ ಸವೇನ ಚ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ದೇವತ್ವೇ ಸ್ತನವೀತಪೃಷ್ಠಾಯಾಮದಂತಧಮಾದ್ಯೇಶೋ ವೈಶ್ವಾನರೋ ರಶ್ಮಿಭಿರ್ಮಾ ಪುನಾದೋ ಪೃಥಿವೀಪೈ ಸಾಪಯೋಭಿಃ ಬೃಹದ್ಭಿಃ ಸವಿತಾಸ್ರಭಿಃ ಅಗ್ನೇ ದಕ್ಷಯೇ ಪುನಾಹಿಮಾ ಏನಾಪೋ ದಿವ್ಯಂಗಸಃ ಇದಂ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ಸರ್ವಗಂ ಸಬೋಧಮಶ್ನಾದೆ ಪಾವಮಾನೇರ್ಯ ಅಧ್ಯೇತೆ ತಸ್ಮೈ ಸರಸ್ವತೀ ದುಹೇ ಪಾವಮಾನೇ ಸ್ವಸ್ಯಯನೇಃ ಸಂಹೃತೋ ರಸಃ ಪಾವಮಾನೇರ್ತಿ ಸಂದುನಃ ಕಾಮಾನ್ ಸಮರ್ಥಯಂತು ನಃ ಪಾವಮಾನೇ ಸ್ವಸ್ಯಯನೇಃ ಸಂಹೃತೋ ರಸಃ ತೇನ ದೇವ ಪವಿತ್ರೇಣ ತೇನ ಸಹಸ್ರಧಾರೇಣ ಪ್ರಜಾಪತ್ಯಂ ಪವಿತ್ರಂ ತೇನ ಬ್ರಹ್ಮವಿದೋ ವಯಂ ಇಂದ್ರಸ್ವನೀತಿ ಸಹ ಮಾ ಪುನಾತೋ नमो राजा प्रमृणाभिः पुनातु मार्जगञ्च्यापुनातोर्भुवत्सुवः तच्छंयोरावृणीमहे दातुं यज्ञपदये स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषज शन्नो अस्तद्विपदे चतुष्पदे शान्तिः शान्तिः शान्तिः. सर्वाणि छन्दागुंसि एतस्याम् इष्ट्याम् अनोच्छानीत्यनो उच्छानीति आहुः वै एतत् वीर्यं यत् गगते उष्णिः जगत्यै यत् उष्णिः गगभावित्युष्णिः गगभौ अन्वाहेत्यनु आहतेन एव सर्वाणि छन्दागुंसि अवेति रुन्धे गायत्री वै एकायत् उष्णिः आयानि अधीति अक्षराणि चतुष्पादैति चतुः पादः एवाते पशवः यथा पुरोडासे पुरोडासः अधीति एवात् ऋचि अधीति अक्षराणि यत् जगत्या परिदध्यादिति परिदध्यात् अन्तं यज्ञं गमयेत् दृष्टुभा परिति दधाति इन्द्रियां वै वीर्यं दृष्टके इन्द्रिये एव वीर्ये यज्ञं प्रतीति स्थापयति न अन्तं गमयति अग्ने
त्रीते वाजिनाद्रे सधस्थेति सधा इति त्रिवत्येति त्रिवत्या परीति दधाति सर्ववत्वायेति सर्ववत्वाया सर्वः वै एषः यज्ञः यत् त्रिधातवीयं कामाय कामायेति कामाय प्रीति युज्यते सर्वेभ्यः हि कामेभ्यः यज्ञः प्रयुज्यत इति प्रायुज्यते त्रिधातवीयेन यजेताभिचरन्नित्यभिचरन् सर्वः वै एषः यज्ञः यत् त्रिधातवीयं सर्वेण एवायेनं यज्ञेन अभीति शृणुते एवायेनं एतया एवायजेताभिचर्यमाण इत्यभिचर्यमाणः सर्वः वै एषः यज्ञः यत् त्रिधातवीयं सर्वेण एवायज्ञेन यजते नायनं अभिचरन्नित्यभिचरन् शृणुते एतया एवायजेता सहस्रेण यक्ष्यमाणः प्रजातपितिप्रा जातम् एवायेन दधाति एतया एवायजेता सहस्रेण ईजानः अन्तं वै एषः पशूनां गच्छति यः सहस्रेण यजते प्रजापतिरिति प्रजापतिः खलु वै पशून् त्रिधातवीयेन एवाया एवं विद्वान् त्रिधातवीयेन पशुकाम इति पशु यजते स्मात् एवायोनेः प्रजापतिरिति प्रजापतिः पशून् असृजत तस्मात् एवायेनान् सृजते उपेति येनम् उत्तरमित्युत्तरम् सहस्रं नमति देवताभ्यः वै एषः येति वृच्यते यः इति उक्त्वा न यजते त्रिधातवीयेन यजेता सर्वः वै एषः यज्ञः यत् त्रिधातवीयं सर्वेण एव यज्ञेन न देवताभ्यः येति वृच्यते द्वादशकपाल इति द्वादशकपालः पुरोडासः भवति ते त्रयः कपाला चतुः कपालाः दृश्यमर्धत्वायेति दृश्यमर्धत्वाय त्रयः पुरोडासाः भवन्ति त्रयः इमे लोकाः येषां लोकानाम् आप्यै उत्तर उत्तर इत्युत्तरः उत्तरः जायान् भवति एव इमा हि इमे लोकाः यवमय इति यवमयः मध्ये एतदेवै अन्तरिक्षस्य रूपम् समृद्ध्या इति समृद्धिः सर्वेषाम् अभिगमयन्नित्यभिगमयन् अवेति इति अजम्बट्कारमित्यजम्बटकारम् हिरण्यं ददाति तेजः एव अवेति रुन्धे तार्प्यं ददाति पशून् एव अवेति रुन्धे धेनुं ददाति आचरयित्या आचरः एव अवेति रुन्धे साम्नः वै एषः वर्णः यत् हिरण्यं यजुषां तार्प्यं उत्सामदानामित्युक्था मदानां धेनुः एतान् एव सर्वान् वर्णान् अवेति रुन्धे वेन्द्रमिति वेन्द्रं सोमं येते अहरते तस्मिन् इन्द्रः उपाहवमित्युपाहवम् ऐच्छता तं नावेति अक्वयता पुत्रा मे अवधिः इति सः यज्ञवेशसमिति यज्ञावेशसहेति प्रासः सोमम् अपिबते तस्य यत् अत्यशिष्यते तदेत्वष्टा आहवनीयमित्याहवनीयम् उपाप्रेति अवर्तयते स्वाहा इन्द्रशत्रुरितीन्द्रशत्रुः वर्तस्वा इति सः यावत् ऊर्ध्वा परा विद्यति परा विद्यति तावति त्वया एवावीति अरमता यदि वाः तावत् प्रवणमिति प्रावण आसीत् यदि वाः तावत् अधीति अग्नेः आसीत् सः सम्भवन्निति सम्भवन् अग्नि सोमावित्यग्नि सोमो अभिसमिति अभवते सः इषुमात्रमिषुमात्रमिति इषुमात्रम् इषुमात्रम् विश्वन् अवर्धते
सा इमान् लोकान् अवृणोति यत् इमान् लोकान् अवृणोति तत् वृत्रस्य वृत्रत्वमिति वृत्रात्वं तस्मात् इन्द्रः अभिभेते अपीति त्वट्टाः तस्मै त्वट्टाः वज्रौ अरिञ्जते तवा वै सः वज्रः आसीत् उद्यन्तमित्युत यन्तं न अशक्नोत् अथ वै तर्हि विष्णोः अन्या देवता आसीत् सा ब्रवीत् विष्णोः यति इदं हरिष्यावः येन अयम् इदम् इति सा विष्णोः त्रेधा आत्मानः वीनीति अधत्ता पृथिव्यां तृतीयाम् अन्तरिक्षे तृतीयां दिवि तृतीयाम् अभिपर्यावर्तादित्यभिपर्यावर्तात् हि अभिभेदे यदे पृथिव्यां तृतीयाम् आसीत् तेन इन्द्रः वज्रम् उदिते अयच्छते विष्णुनुस्थित इति विष्णु अनुस्थितः सा ब्रवीत् मामे प्रतिहः अस्ति वै इदम् मयि वीर्यं तत् ते प्रतिदास्यामि इति तत् अस्मै प्रति अयच्छते तत् प्रतीति अगृह्णात् अधा आहामः इति तत् विष्णवे अधिप्रेति अयच्छते तत् विष्णुः प्रतीति अगृह्णात् अस्मासु इन्द्रः इन्द्रियां दधातु इति यद् अन्तरिक्षे तृतीयाम् आसीत् तेन इन्द्रः वज्रम् उदिति अयच्छते विष्णुनुस्थित इति विष्णुनुस्थितः सा ब्रवीत् मामे प्रतिहः अस्ति वै इदं मयि वीर्यं तत् ते प्रतिदास्यामि इति तत् अस्मै प्रति अयच्छते तत् प्रतीति अगृह्णात् द्विः मा अधाः इति तत् विष्णवे अधिप्रेति अयच्छते तत् विष्णुः प्रतीति अगृह्णात् अस्मासु इन्द्रः दधातु इति यत् दिवि तृतीयाम् आसीत् तेन इन्द्रः वज्रम् उदिति अयच्छते विष्णुनुस्थिता इति विष्णुनुस्थितः सा ब्रवीत् मामे प्रतिहः येन इदम् अस्मि तत् ते प्रतिदास्यामि इति त्वी इति अब्रवीत् सन्धामिति सा तां तु समिति तथा वहि त्वाम् एव प्रेति विशानि इति यत् मां विशेरिति प्रासेः किं महाभुञ्जाः इति अब्रवीत् त्वाम् एव इन्द्रिया तव भोगाय त्वां प्रेति विषेयम् इति अब्रवीत् वृत्रः प्रेति अभिशते उदरं वै वृत्रः क्षुत् खलु वै मनुष्यस्य भ्रातृयः याः एव वेदाहन्ति क्षुधां भ्रातृयम् तद् अस्मै प्रेति अयच्छते तद् प्रतीति अगृह्णात् त्रिः महा अधाः इति विष्णवे अधिप्रेति अयच्छते तद् विष्णोः प्रतीति अगृह्णात् अस्मासु इन्द्रः इन्द्रियां दधातु इति यत् अयच्छते त्रिः प्रत्यगृह्णादिति प्रति अगृह्णात् तद् त्रिधातोरिति त्रिधातोः त्रिधातुत्वमिति त्रिधातु त्वं यत् विष्णोः अन्वतिष्ठतेत्यनो अधिष्ठता विष्णवे अधिप्रेति अयच्छते तस्मात् ऐन्द्रा वैष्णवमित्यैन्द्रा वैष्णवं हविः भवति यत् वै इदं किं च तद् अस्मै एतत् प्रेति अयच्छते ऋचः सामानि यजोगुंसि सहस्रं वै अस्मै एतत् प्रेति अयच्छते तस्मात् सहस्रदक्षिणमिति सहस्रदक्षिणं देवाः वै राजन्यात् जायमानात् अभिभयोः अन्तः एव सन्तं दाम्ना अपेति औम्भन् सः वै एषः भगित्यपउब्धः जायते यत् राजन्यः यत् वै एषः अनबोध इत्यनपउब्धः जायेत वृत्राणि घ्नन् चरेते यम्
कामयेत राजन्यम् अनबोध इत्यनबुद्धः जायेत वृत्रान् घ्नन् इति तस्मै एतम् ऐन्द्राबार्हस्पत्यमित्यैन्द्राबार्हस्पत्यम् क्षरम् निरदेवपेत ऐन्द्रः वै राजन्यः ब्रह्मा बृहस्पतिः ब्रह्मणा एवायनम् दाम्नः अपोम्भनादित्यपम्भनात् मुञ्चति हिरण्मयम् दामा दक्षिणा साक्षादिति साक्षात् एवायनम् दाम्नः अपोम्भनादित्यपम्भनात् मुञ्चति नवो नव इति नवः नवः भवति जायमानः अन्नाः हेतुः उषसाम् येति अग्रे भागम् देवेभ्यः वीति दधाति आयन्नित्यायन् प्रेति चन्द्रमाः चरति दीर्घ आयोऽयम् आदित्याः अगुंसम् आप्यायन्तीत्याप्यायन्ति यम् अक्षितम् अक्षितयः पिबन्ति तेन नः राजा वरुणः बृहस्पतिः येति प्याययन्तो भुवनस्य प्राच्याम् दिशि त्वम् इन्द्रासि राजा उत उदीत्याम् वृत्रहन्निति वृत्रहन् वृत्रहेति वृत्राः असि यत्रायन्ति श्रोत्याः तदेदिताम् दक्षिणतः वृषभः येति हव्यः इन्द्राय वीणा परेति जयातैः अधिराज इत्यधिराजः राजस्विति राजसो राजयाति विश्वाः हि भूयाः वर्धनाः अभिष्टिः वसज्जगित्युपासद्यः नमस्यः यथा असत् आस्य इत एव प्रेतिरिचे महित्वमिति महे दिवः पृथिव्याः वरेदे अन्तरिक्षात् स्वराडिति स्वराड् इन्द्रादमे विश्वगोत्तः स्वरिः अमत्रः ववक्षे रणाय अभीति त्वः सुरान्नो अदुग्धाः युवतेन ईशान अस्य जगतः सुवकृसमिति सुवः ईशान इन्द्रदस्सुरः ताम् इति हि अवामहे साता वाजस्य त्वाम् वृत्रेषु इन्द्रसत्पतिमिति सत्पतिम् नरः त्वाम् काष्ठासु अर्वतः यदेवः इन्द्रते सताम् सताम् भूमेः उतास्योः त्वा वज्रन्ने सहस्रम् सूर्याः अन्विदिना जातम् अष्टारोदशी इति पिबा सोमम् इन्द्रामन्दतु त्वाय सुषावा हर्यस्वेति हरि अश्वा अद्रिः सोदोः बाहुभ्यामिति बाहुभ्याम् प्रियत इति सोयतः न अर्वा रेवतीः नः सधवाद इति सधादः इन्द्रे सन्तो तु विवाजा इति तु विवाजाः क्षमन्तः उदिति अग्ने शुचयः तावामीति ज्योतिषा उदिति ओत्याम् जातवे समिति जाता मेधसप्ता हरिदः रथे वहन्ति देवा सूर्या शोचिः केशम् विचक्षणेति विचक्षणा चित्रम् देवानाम् उदिति अगात् अनेकम् चक्षुः मित्रस्य वरुणस्य अग्नेः अप्राह द्यावा पृथिवी इति द्यावा पृथिवी अन्तरिक्ष सूर्यः आत्मा जगतः तत्सुषः च विश्वे देवाः वृथा इत्यर्थ वृथा ऋतुभिः हवन श्रुत इति हवन श्रुतम् वयः विश्वे देवाः शृणुत इमम् हवन् मे ये अन्तरिक्षे ये उपेतिद्यविस्सा ये अग्निजिह्वा इत्यग्निजिह्वाः उदावाः यजत्राः आदद्य अस्मिन् बर्हिषि मादयध्वम्
विश्वरूप इति विश्वारूपः वै त्वाष्ट्रः पुरोहित इति पुरोहितः देवानाम् आसीते स्वस्तिजः असुराणां तस्य त्रीणि शीर्षाणि आसन्ने सोमपानमिति सुरापानमिति सुरापानम् अन्नादनमित्यन्नादनं सा प्रत्यक्षमिति प्रत्यक्षम् देवेभ्यः भागम् अवदते परोक्षमिति परः अक्षम् असुरेभ्यः सर्वस्मै वै प्रत्यक्षमिति प्रत्यक्षम् भागम् वदन्ति यस्मै एव परोक्षं वदन्ति परोक्षमिति परः अक्षौ वदन्ति तस्य भागः उदितः तस्मादेन्द्रः विभेदे इदं वै राष्ट्रं वीति पर्यावर्तयतीति आवर्तयति इति तस्य वज्रम् आदायेत्याह शीर्षाणि अच्छिनते यते सोमपानमिति सोमापानम् आसीते
सः कपिञ्जलः अभवत् यत् सुरापानमिति सुरापानं सः कलविङ्गः यत् अन्नादनमित्यन्नादनं सः दित्तिरिः तस्य अञ्जलिना ब्रह्महत्यामिति ब्रह्महत्यामुपेति अगृह्णात् तत् स्वकृतमिति स्वकृतं निरिणाम् अभवत् तस्मात् आहिताग्निरित्याहिता अग्निः श्रद्धा देव इति श्रद्धा देवः स्वकृत इति स्वकृते इरिणेन अवेति सेते ब्रह्महत्याया इति ब्रह्महत्यायैः एषः वर्णः सः वनस्पतीन् उपेति असीदते अस्यै ब्रह्महत्याया इति ब्रह्महत्यायै प्रतीति गृहाणा इति सा अब्रवीत् वरं वृणे खातात् परा भविष्यन्तीति परा भविष्यन्ति वन्येः तदा मारेति भुवम् इति पुराते आसीते सः कपिञ्जलः अभवत् यत् सुरापानमिति सुरापानं सः कलविङ्गः यत् अन्नादनमित्यन्नादनं सः दित्तिरिः तस्य अञ्जलिना ब्रह्महत्यामिति ब्रह्महत्याम् उपेति अगृह्णात् तत् स्वकृतमिति स्वकृतम् निरिणाम् अभवत् तस्मात् आहिताग्निरित्याहिता अग्निः श्रद्धा देव इति श्रद्धा देवः स्वकृत इति स्वकृतेः इरिणेन अवेति स्येते ब्रह्महत्याया इति ब्रह्महत्यायैः एषः वर्णः सः वनस्पतीन् उपेति असीदते अस्यै ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयं प्रतीति गृहाणा इति सा अब्रवीत् वरं वृणे खातात् परा भविष्यन्तीति परा भविष्यन्ति मन्येः तदा मा परेति भुवम् इति पुराते संवत्सरादिति संवत्सरात् अपीति रोहात् इति अब्रवीत् तस्मात् पुरा संवत्सरादिति संवत्सरात् पृथिव्यै खातम् अपीति रोहति वारे व्रतमिति वारे व्रतं हि अस्ति तृतीयं ब्रह्महत्याया इति ब्रह्महत्यायै प्रतीति अगृह्णात् तत् स्वकृतमिति स्वकृतम् इरिणाम् अभवत् तस्मात् आहिताग्निरित्याहिता अग्निः श्रद्धा देव इति श्रद्धा देवः स्वकृत इति स्वकृतेः इरिणेन अवेति स्येते ब्रह्महत्याया इति ब्रह्महत्यायैः एषः वर्णः सः वनस्पतीन् उपेति असीदते अस्यै ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयं प्रतीति गृह्णीता इति ते अब्रुवन् वरं वृणामहे वृक्णात् परा भविष्यन्त इति परा भविष्यन्तः मन्यामहे ततः मा परेति भूमा इति आवृश्चनादित्या आवृश्चनात् महाभूयां उदिति तिष्ठान् इति अब्रवीत् तस्मात् आवृश्चनादित्या आवृश्चनात् वृक्षाणां भूयागं सः उदिति तिष्ठन्ति वारे व्रतमिति वारे व्रतं हि येषां तृतीयां ब्रह्महत्याया इति ब्रह्महत्यायै प्रतीति अगृह्णन् सः निर्यास इति निःयासः अभवत् तस्मात् निर्यासस्येति निःयासस्य न आस्य ब्रह्महत्याया इति ब्रह्महत्यायै एषः वर्णः असो इति खलु यः एव लोहितः वाह आवृश्चनादित्या आवृश्चनात् निर्येषतीति निःयेषति तस्य न आस्यं कामम् अन्यस्य सः श्रीसकंसादम् उपेति असीदते अस्यै ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयां प्रतीति गृह्णीता इति ताः अब्रुवन् वरं वृणामहे ऋत्वियात् प्रजामिति प्रजां विन्दामहे येति विजनितो ऋतिविजनितो समिति भवामा इति तस्मात् ऋत्वियात् श्रियः प्रजामिति प्रजा विन्दन्ते कामो येति विजनितो ऋतिविजनितो समिति भवन्ति वारे व्रतमिति वारे व्रतौ हि आसां तृतीयां ब्रह्महत्याया इति ब्रह्महत्यायै प्रतीति अगृह्णन् सा बलवत्वा
वासा इति मलवते वासाः अभवत् तस्मात् मलवद्वाससेति मलवते वाससाः न समिति वदेत न सः आसीत न अस्याः अन्नम् अद्याते ब्रह्महत्याया इति ब्रह्महत्या हि एषा वर्णम् प्रतिमुच्येति प्रतिमुच्य आस्ते अथो इति खलु अभ्यञ्जनमित्यभिअञ्जनं वा श्रियाः अन्नम् अभ्यञ्जनमित्यभिः एव न प्रतिगृह्यमिति प्रतिगृह्यम् कामम् अन्यत् इति या मलवद्वाससमिति मलवते वाससं सम्भवन्ति इति सम्भवन्ति यः ततः जायते सः अभिदत्तगित्यभिदत्तः याम् अरण्ये तस्यैस्तेन याम् पराजीं तस्यै क्रीतमुखीति क्रीतामुखी अपकल्पयित्यपकल्पः यास्मादि तस्याः अप्सित्यपसो मारुकः या अभ्यङ्गयित्यभिः तस्यै दुश्चर्मेति दुः चर्मा या प्रलिखत इति तस्यै खलतिः अपमारीत्यपमारी या आङ्क्तयित्या अङ्क्ते तस्यै कानः या ततः धावते तस्यै स्यावदन्निति स्यावत् या नखानि निकन्दत इति निकन्दते तस्यै कुणखी या गृह्णति तस्यै क्लीबः सृजति तस्याः उद्बन्धुक इत्युतो बन्धुकः या पर्णेन पिबति तस्याः उन्मादुक इत्युतो या खर्वेण पिबति तस्यै खर्वः तिस्रः रात्रिः व्रतं चरेत् अञ्जलिना वा पिबेत् अखर्वेण वा पात्रेण प्राजायै गोपीठाया त्वष्टा हतपुत्र इति हता पुत्रः वीन्द्रमिति वीन्द्रं सोमं येति अहरते तस्मिन् इन्द्रः बहवमित्युपहवम् ऐच्छता तं नावेति अक्वयता पुत्रं मे अवधिः इति सः यज्ञवेशसमिति यज्ञवेशं कृत्वा प्रासहेति प्रासः सोमम् अपिबत् तस्य यत् अशिच्यतेत्यति अशिच्यता तदेवक्ता हवनीयमित्याहवनीयम् उपप्रेति अवर्तयते स्वाहा इन्द्रशत्रुरितीन्द्रशत्रुः वर्धस्व इति यत् अवर्तयत् यत् वृत्रस्य वृत्रत्वमिति वृत्रात्वं यत् अब्रवीत् स्वाहा इन्द्रशत्रुरितीन्द्रशत्रुः वर्धस्व इति तस्मात् अस्य इन्द्रः शत्रुः अभवत् सम्भवन्निति सम्भवन् अग्निशोमावित्यग्नि अभीतिमिति अभवत् सः इषुमात्रमिषुमात्रमिषुमात्रं विश्वं अवर्धत सः इमान् लोकान् अवृणोत् यत् इमान् लोकान् अवृणोत् तत् वृत्रस्य वृत्रत्वमिति वृत्रत्वं तस्मात् इन्द्रः अभिभेते सः प्रजापतिमिति प्रजापतिमुपेति अधावत् शत्रुः मे अजनि इति तस्मै वज्रं सिक्त्वा प्रेति गच्छते एतेन इति तेन अभीति आयता तौ अब्रूतामग्निशोमावित्यग्नि सोमौ मा प्रेति आवम् अनुतः स्वहा इति मम वै युवां सः इति अब्रवीत् माम् अभीति इति तौ भागधेयमिति भागधेयम् ऐच्छेतां ताभ्याम् एताम् अग्निशोमीयमित्यग्नि सोमीयम् एकादशकपालमित्येकादशकपालम् पूर्णमासैरे पूर्णमासेः प्रेति अयच्छते तौ अब्रूतामभीति सन्दट्टाविति सन्दट्टौ वै स्वहा न शक्रुवः अयितुमित्यायेतुम् इति सः इन्द्रः आत्मनः शीतरोराविति शीतरोरौ अजनयते तत् शीतरोरयोरिति शीतरोरयोः जन्म यः एव शीतरोरयोरिति शीतरोरयोः जन्म वेदनायनम् शीतरोराविति शीतरोरौ हतः ताभ्याम् येनम् अभीति अनयते तस्मात् जप्यमानात् अग्निशोमौ निरिति अग्रामो निरति अग्र
विक्रामतां प्राणापानामिति प्राणापानौ वै एनं तेन तत् अजहितां प्राण इति प्राणः वै दक्षः अपान इत्यपानः क्रतुः तस्मात् दण्ड्यभ्यमानः ब्रूयाते मयि चक्रतु इति दक्षा क्रतु इति प्राणापानामिति प्राणापानौ आत्मन्ने धत्तेः सर्वो आयुः येति सः देवता देवताः वृत्रात् नरो येति निहूयावात्राघ्नमिति वात्राघ्नः हवि पूर्णमादयति पूर्णमादेति अवपते घ्नन्ति वै एनमो पूर्णमादयति पूर्णमादेति अमावास्यायामित्यमावास्यायाम्यायन्ति तस्मात् मात्राघ्नि इति मात्राघ्नि पूर्णमादयति पूर्णमादेः अन्विति उच्येते इति वृधन्वति इति वृधन्वति अमावास्यायामित्यमावास्यायां तते सर्गस्थाप्येति संस्थाप्य वार्त्रघ्नमिति वार्त्रघ्नः हवि वज्रम् आदायेत्यादाय पुनः अभीति आयताते इति अब्रूताम्बरम् द्यावा पृथिवी इति द्यावा पृथिवी मातेति आह आवयोः वै सदा इति ते इति अब्रूताम्बरं वृणावहे नक्षत्रविहिते नक्षत्रा विहिता अह असानि इति असौ अब्रवीते चित्रविहितेति चित्रा विहिता अहम् इति इयं तस्मात् नक्षत्रविहितेति नक्षत्रा विहिताः असौ चित्रविहितेति चित्रा विहिता इयं यः एवं द्यावा पृथिव्योर्दिद्यावा पृथिव्योः वरं वेदायेति येनो वरः गच्छति ताभ्याम् एव प्रसूतः वृत्राहन्यते देवाः वृत्रं हत्वा अग्निशोमावित्यग्नि सोमो अब्रुवन्ने हव्यम् अहवहतमिति तौ अब्रूताम् अपतेजसा विद्यपतेजसो वैद्यौ वृत्रे वैद्ययोः तेजः इति ते अब्रुवन्ने कः इदम् अच्छायेति इति गौः इति अब्रुवन्ने गौः वाव सर्वस्य मित्रम् इति सा अब्रवीते श्रेयोवतीयायत् सम्भूतं भूतं चित्रकेतु प्रभानाभान् ब्रह्मान् ज्योतिष्मागस्तेजस्वानाथवर्गस्तवन्नभितवन् रोचमानशोभन शोभमान कल्याणः
ధనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్యభారంబు నిలుప పతి మదన సుఖ రాజ్యభారంబు నిలుప वरं वृणैमयि एव सदा उभयेन वृणजाद्वैः इति तद्गौः यदि आहरते तस्माद् कवि सदा उभयेन भृञ्जते एतते वै अग्नेः तेजः यदि घटम् एतते सोमस्य यदि पयः यः एवम् अग्निसोमयोरित्यग्नि सोमयोः तेजः वेद तेजस्वी एव भवति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति किं देवत्यमिति किं देवत्यं पौर्णमासमिति पौर्णमासम् इति प्राजापत्यमिति प्राजापत्यम् इति ब्रूयाते तेन इन्द्रं ज्येष्ठं पुत्रं निरवासाय यदितिनिः अवासायेते इति तस्मात् ज्येष्ठं पुत्रं धनेन निरवसाययन्तीतिनिः अवसाययन्ति इन्द्रं वृत्रं जग्धिवागं संमृधा अभिप्रेति अवेपन्तासायेतम्
वैमृधां पूर्णमास इति पूर्णमासे अनुनिर्वाप्यमित्यनो निर्वाप्यम् अपश्यते तां निगृति अवपदेतेन वै सः मृधः अपेति आहतायते वैमृधः पूर्णमास इति पूर्णमासेः अनुनिर्वाप्य इत्यनो निर्वाप्यः भवति मृधः एव तेन यजमानः अपेति हते इन्द्रः वृत्रां हत्वा देवताभिः च इन्द्रियेण च वीति आर्धता सः एताम् आग्नेयाम् अष्टाकपालमित्यष्टाकपालम् अमावास्यायामित्यमावास्यायाम् अवश्यते ऐन्द्रं दधीतां निरति अवपते तेन वै सः देवताः च इन्द्रियं च अवेति अरुन्धायते आग्नेयः अष्टाकपाल इत्यष्टाकपालः अमावास्यायामित्यमावास्यायां भवति ऐन्द्रं दधि देवताः च एव तेन इन्द्रियं च यजमानः अवेति रुन्धे इन्द्रस्य वृत्तं जघ्नुषः इन्द्रियं वीर्यं पृथिवीम् अनुवीति आर्च्छते सः ओषधयः विरुधः अभवन् सः प्रजापतिमिति प्रजापतिः उवेति अधावते वृत्रं मे जघ्नुषः इन्द्रियं वीर्यं पृथिवीम् अनुवीति आरते तत् ओषधयः विरुधः अभूवन् सः प्रजापतिरिति प्रजापतिः पशून् अब्रवीत् एतत् अस्मै समिति नयता इति तत् पशवः ओषधीभ्य इत्योषधीभ्यः अधीति आत्मन् समिति अनयन् तत् प्रतीति अदुहन् यत् समनयन्निति सम् अनयन् तत् सान्नायस्येति सान्नायस्य सान्नायत्वमिति सान्नायस्वं यत् प्रत्यदुहन्निति प्रति अदुहन् तत् प्रतिधुष इति प्रतिधुषः प्रतिधुक्त्वमिति प्रतिधुक्त्वं समिति अनेषु प्रतीति अधुक्षन् न तु मयि श्रयते इति अब्रवीत् एतत् अस्मै श्रुतां कुरुता इति अब्रवीत् तत् अस्मै श्रुताम् अकुर्वन् इन्द्रियां वा अस्मिन् वीर्यं तत् अस्मकन् तत् श्रुतस्य सत्त्वमिति श्रुता त्वां समिति अनेषु प्रतीति अधुक्षन् श्रुताम् अक्रन् न तु माधिनोति इति अब्रवीत् एतत् अस्मै दधि कुरुता इति अब्रवीत् तत् अस्मै दधि अकुर्वन् तत् येनम् अधिनोते तत् दध्ना दधित्वमिति दधि ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति दध्ना पूर्वस्य अवधेयमित्यवधेयो दधिः पूर्वं क्रियते इति अनाधृत्येत्यनाधृत्या तत् श्रुतस्य एव पूर्वस्य अवेति जेते इन्द्रियं एव अस्मिन् वीर्यं श्रुत्वा दध्ना वरिष्ठात् हिनोति यथा पूर्वमिति यथा पूर्वम् उपेति यति यत् भूतिकैः वापर्णवल्कैरिति वर्णावल्कैः वाः आतञ्चादित्या आतञ्चात् सौम्यां तत् यत् क्वलैः राक्षसां तत् यत् तण्डुलैः वैश्वदेवमिति वैश्वदेवं तत् यत् आतञ्चनेनेत्या आतञ्चनेन मानुषा तत् यत् दध्ना तत् सेन्द्रमिति सा इन्द्रं दध्ना एति तनक्ति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। భాగ్యంబు
బోన మారగించు మటంచు బడి బడిని కడు విన్నపము సేయగా అడబాల సతి బోన మారగించు మటంచు బడి బడిని కడు విన్నపము సేయగా ಹುಡುಗನಿ ಪರಾಕುತೋ నుండి నెచ్చలి మీద ಹುಡುಗನಿ పరాకుతో నుండి నెచ్చలి మీద బడలి పొరగినది నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులానా అడపంబు సతి వీడేమవధరింపు మటంచు అడరి కపురపు పలుకందియగా అడపంబు సతి వీడేమవధరింపు మటంచు అడరి కపురపు పలుకందియగా కడకంట చూడదిదే కాతాళము మరపో కడకంట చూడదిదే కాతాళము మరపో పడతి ఎప్పుడు నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము
ॐ